पहले स्वस्ति वाचन के 21 मंत्र तक हमने अभ्यास किया था। आज 22वें मंत्र से पेज नंबर 16 पृष्ठ संख्या 16 पर 22वें मंत्र से शुरू करते हैं। आज ओम स्वस्तिरिद्धि प्रपथे, ओम स्वस्तिरिद्धि प्रपथे, ओम स्वस्तिरिद्धि प्रपथे। मैं एक बार बोलूंगा, आप लोग मेरे साथ में फिर बाद में 2 बार बोलना है। जब मैं एक बार बोलता हूं आप लोगों को सुनना है ध्यान से। आगे करते हैं। श्रेष्ठारेक्नस्वत्यभि, श्रेष्ठारेक्नस्वत्यभि, श्रेष्ठारेक्नस्वत्यभि। या वाममेति, या वाममेति, या वाममेति। सानो अमासो, सानो अमासो, सानो अमासो। अरणे निपातु, अरणे निपातु, अरणे निपातु। स्वावेशा भवतु देवगोपा, स्वावेशा भवतु देवगोपा, स्वावेशा भवतु देवगोपा। ईशेत्वोर्जेत्वा, ईशेत्वोर्जेत्वा, ईशेत्वोर्जेत्वा। वायवस्थ, वायवस्थ, वायवस्थ। देवो वस्सविता, देवो वस्सविता, देवो वस्सविता, देवो वस्सविता। प्रार्पयतु श्रेष्ठतमाय, प्रार्पयतु श्रेष्ठतमाय, प्रार्पयतु श्रेष्ठतमाय। कर्मण आप्या, कर्मण आप्या, कर्मण आप्या। यध्वमग्न्या, यध्वमग्न्या, यध्वमग्न्या। इन्द्राय भागम्, इन्द्राय भागम्, इन्द्राय भागम्। प्रजावतीरणमीवा, प्रजावतीरणमीवा, प्रजावतीरणमीवा। अयक्ष्मामावस्तेन, अयक्ष्मामावस्तेन, अयक्ष्मामावस्तेन। ईशतमाघशगुंसो, ईशतमाघशगुंसो, ईशतमाघशगुंसो। ध्रुवा अस्मिन् गोपतौ, ध्रुवा अस्मिन् गोपतौ, ध्रुवा अस्मिन् गोपतौ। स्यात बह्वीर्यजमानस्य, स्यात बह्वीर्यजमानस्य, स्यात बह्वीर्यजमानस्य। पशून् पाहि, पशून् पाहि, पशून् पाहि। ओ आनो भद्राः क्रतवो, आनो भद्राः क्रतवो, आनो भद्राः क्रतवो। यन्तु विश्वतो दब्धासो, यन्तु विश्वतो दब्धासो, यन्तु विश्वतो दब्धासो। अपरीतास उद्भिदः, अपरीतास उद्भिदः, अपरीतास उद्भिदः। देवानो यथा, देवानो यथा, देवानो यथा। सदमिद्वृधे, सदमिद्वृधे, सदमिद्वृधे।
असन्नप्रायुवो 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 रक्षितारो दिवे दिवे रक्षितारो दिवे दिवे रक्षितारो दिवे दिवे देवानां भद्रा देवानां भद्रा देवानां भद्रा सुमतिर्ऋजूयतां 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 देवानागुं रातिरभिनो देवानागुं रातिरभिनो देवानागुं रातिरभिनो निवर्ततां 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 देवानागुं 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 सख्यमुपसेद्दिमा वयं सख्यमुपसेदिमा वयं सख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे देवान आयुः प्रतिरन्तु जीवसे देवान आयुः प्रतिरन्तु जीवसे तमीशानं जगतस्तस्थुषस्पतिं तमीशानं जगतस्तस्थुषस्पतिं तमीशानं जगतस्तस्थुषस्पतिं धियं जिन्वमवसे धियं जिन्वमवसे धियं जिन्वमवसे धियं जिन्वमवसे हूमहे वयं हूमहे वयं हूमहे वयं पूषाणो यथा पूषाणो यथा पूषाणो यथा वेदसामसद्वृधे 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 रक्षिता पायुरदब्धस्वस्तये रक्षिता पायुरदब्धस्वस्तये रक्षिता पायुरदब्धस्वस्तये स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु स्वस्ति नो बृहस्पतिर्दधातु स्वस्ति नो बृहस्पतिर्दधातु भद्रं कर्णेभिः शृणुयाम देवा भद्रं कर्णेभिः शृणुयाम देवा भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुं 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 सस्तनूभिर्व्यसेमहि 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 देवहितं यदायुः देवहितं यदायुः देवहितं यदायुः अग्न आयाहि वीतये अग्न आयाहि वीतये अग्न आयाहि वीतये गृणानो हव्यदातये गृणानो हव्यदातये
गृणानो हव्यदातये निहोता आसत्सि बर्हिषि निहोता आसत्सि बर्हिषि निहोता आसत्सि बर्हिषि त्वमग्ने यज्ञानां त्वमग्ने यज्ञानां त्वमग्ने यज्ञानां होता विश्वे येषां हितः होता विश्वे येषां हितः होता विश्वे येषां हितः देवेभिर्मानुषे जने देवेभिर्मानुषे जने देवेभिर्मानुषे जने ये त्रि सप्ताः पारयन्ति विश्वा ये त्रि सप्ताः पारयन्ति विश्वा ये त्रि सप्ताः पारयन्ति विश्वा रूपाणि बिभ्रातः रूपाणि बिभ्रातः रूपाणि बिभ्रातः वाचस्पतिर्बला तेषां वाचस्पतिर्बला तेषां वाचस्पतिर्बला तेषां तन्वो अद्य दधातु मे तन्वो अद्य दधातु मे तन्वो अद्य दधातु मे इति स्वस्ति वाचनम्। अथ शान्तिकरणम्। ॐ शन्न इन्द्राग्नि ॐ शन्न इन्द्राग्नि ॐ शन्न इन्द्राग्नि भवतामवोभिः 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 शन्न इन्द्रावरुणा रातहव्या शन्न इन्द्रावरुणा रातहव्या शन्न इन्द्रावरुणा रातहव्या शमिन्द्रा सोमा शमिन्द्रा सोमा शमिन्द्रा सोमा सुविता यशयोः सुविता यशयोः सुविता यशयोः शन्न इन्द्रा पूषण शन्न इन्द्रा पूषण शन्न इन्द्रा पूषण वाजसातौ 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 शन्नो भगः शमुनः शंसो शन्नो भगः शमुनः शंसो शन्नो भगः शमुनः शंसो शन्नो भगः शमुनः शंसो अस्तु शन्नः पुरन्धिः अस्तु शन्नः पुरन्धिः अस्तु शन्नः पुरन्धिः शमुसन्तुरायाः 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 शन्नः सत्यस्य सुयमस्य शन्नः सत्यस्य सुयमस्य शन्नः सत्यस्य सुयमस्य शंसः शन्नो शंसः शन्नो शंसः शन्नो अर्यमा पुरुजातो अस्तु अर्यमा पुरुजातो अस्तु अर्यमा पुरुजातो अस्तु अर्यमा पुरुजातो अस्तु शन्नो धाता शन्नो धाता शन्नो धाता शमुधर्तानो अस्तु शमुधर्तानो अस्तु शमुधर्तानो अस्तु शन्न उरोचि शन्न उरोचि शन्न उरोचि भवतु स्वधाभिः भवतु स्वधाभिः भवतु स्वधाभिः शम्रोदसी बृहति शम्रोदसी बृहति शम्रोदसी बृहति शन्नो अदृशन्नो शन्नो अदृशन्नो शन्नो अदृशन्नो देवानां सुहवानि सन्तु देवानां सुहवानि सन्तु
देवानां सुहवानि सन्तु शन्नो अग्निर्ज्योतिरनीको शन्नो अग्निर्ज्योतिरनीको शन्नो अग्निर्ज्योतिरनीको अस्तु शन्नो मित्रा अस्तु शन्नो मित्रा अस्तु शन्नो मित्रा वरुणावश्विनाशं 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 शन्नः सुकृतां शन्नः सुकृतां शन्नः सुकृतां सुकृतानि सन्तु सुकृतानि सन्तु सुकृतानि सन्तु शन्न इशिरो शन्न इशिरो शन्न इशिरो शन्न इशिरो अभिवातु वाताः अभिवातु वाताः अभिवातु वाताः अभिवातु वाताः शन्नो द्यावा पृथिवी शन्नो द्यावा पृथिवी शन्नो द्यावा पृथिवी पूर्वहूतौषमन्तरिक्षं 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 दृशयेनो अस्तु दृशयेनो अस्तु दृशयेनो अस्तु शन्न ओषधीर्वनिनो भवन्तु शन्न ओषधीर्वनिनो भवन्तु शन्न ओषधीर्वनिनो भवन्तु शन्नो रजसस्पतिरस्तु जिष्णुः शन्नो रजसस्पतिरस्तु जिष्णुः शन्नो रजसस्पतिरस्तु जिष्णुः शन्नो रजसस्पतिरस्तु जिष्णुः शन्न इन्द्रो वसुभिर्देवो शन्न इन्द्रो वसुभिर्देवो शन्न इन्द्रो वसुभिर्देवो अस्तु शमा आदित्ये अस्तु शमा आदित्ये अस्तु शमा आदित्ये भिर्वरुणः सुशंसाः भिर्वरुणः सुशंसाः भिर्वरुणः सुशंसाः शन्नो रुद्रो शन्नो रुद्रो शन्नो रुद्रो रुद्रेभिर्जलाशः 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 शन्नस्त्वष्टा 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 ग्नाभिरिह शृणोतु ग्नाभिरिह शृणोतु ग्नाभिरिह शृणोतु ग्नाभिरिह शृणोतु शन्नः सोमो भवतु शन्नः सोमो भवतु शन्नः सोमो भवतु ब्रह्म शन्नः शन्नो ब्रह्म शन्नः शन्नो ब्रह्म शन्नः शन्नो ब्रह्म शन्नः शन्नो ग्रावाणश्यमुसन्तु यज्ञाः ग्रावाणश्यमुसन्तु यज्ञाः ग्रावाणश्यमुसन्तु यज्ञाः शन्नस्वरूणां मितयो शन्नस्वरूणां मितयो शन्नस्वरूणां मितयो भवन्तु शन्नः प्रस्वा भवन्तु शन्नः प्रस्वा भवन्तु शन्नः प्रस्वा भवन्तु शन्नः प्रस्वा अश्यं वस्तु वेदीः अश्यं वस्तु वेदीः अश्यं वस्तु वेदीः ॐ शन्नः सूर्य उरुचक्षा शन्नः सूर्य उरुचक्षा शन्नः सूर्य उरुचक्षा उदेतु शन्नश्च तस्रः उदेतु शन्नश्च तस्रः उदेतु शन्नश्च तस्रः प्रदिशो भवन्तु
प्रदिशो भवन्तु प्रदिशो भवन्तु शन्नः पर्वता ध्रुवयो भवन्तु शन्नः पर्वता ध्रुवयो भवन्तु शन्नः पर्वता ध्रुवयो भवन्तु शन्नः सिन्धवः शमुसन्त्वापाः शन्नः सिन्धवः शमुसन्त्वापाः शन्नः सिन्धवः शमुसन्त्वापाः शन्नः सिन्धवः शमुसन्त्वापाः शन्नो अदितिर्भवतु शन्नो अदितिर्भवतु शन्नो अदितिर्भवतु व्रतेभिः शन्नो व्रतेभिः शन्नो व्रतेभिः शन्नो भवन्तु मरुतस्वर्काः भवन्तु मरुतस्वर्काः भवन्तु मरुतस्वर्काः शन्नो विष्णुः शमुपूषा शन्नो विष्णुः शमुपूषा शन्नो विष्णुः शमुपूषा नो अस्तु शन्नो नो अस्तु शन्नो नो अस्तु शन्नो भवित्रं शं वस्तु वायुः भवित्रं शं वस्तु वायुः भवित्रं शं वस्तु वायुः शन्नो देवः सविता शन्नो देवः सविता शन्नो देवः सविता त्रायमाणः शन्नो त्रायमाणः शन्नो त्रायमाणः शन्नो भवन्तु उषसो विभातीः भवन्तु उषसो विभातीः भवन्तु उषसो विभातीः शन्नः पर्जन्यो भवतु शन्नः पर्जन्यो भवतु शन्नः पर्जन्यो भवतु प्रजाभ्यः शन्नः प्रजाभ्यः शन्नः प्रजाभ्यः शन्नः क्षेत्रस्य पतिरस्तु शम्भुः क्षेत्रस्य पतिरस्तु शम्भुः क्षेत्रस्य पतिरस्तु शम्भुः शन्नो देवा विश्वदेवा शन्नो देवा विश्वदेवा शन्नो देवा विश्वदेवा भवन्तु शं सरस्वती भवन्तु शं सरस्वती भवन्तु शं सरस्वती सह धीभिरस्तु सह धीभिरस्तु सह धीभिरस्तु शमभिषा च शमुरातिशा च शन्नो शमभिषा च शमुरातिशा च शन्नो शमभिषा च शमुरातिशा च शन्नो दिव्याः पार्थिवाः शन्नो अप्याः दिव्याः पार्थिवाः शन्नो अप्याः दिव्याः पार्थिवाः शन्नो अप्याः शन्नः सत्यस्य पतयो शन्नः सत्यस्य पतयो शन्नः सत्यस्य पतयो भवन्तु शन्नो अर्वन्तः भवन्तु शन्नो अर्वन्तः भवन्तु शन्नो अर्वन्तः शमुसन्तु गावाः शमुसन्तु गावाः शमुसन्तु गावाः शन्नरिभवः सुकृतः शन्नरिभवः सुकृताः शन्नरिभवः सुकृतः सुहस्ताः शन्नो सुहस्ताः शन्नो सुहस्ताः शन्नो भवन्तु पितरो हवेषु भवन्तु पितरो हवेषु भवन्तु पितरो हवेषु शन्नो अज एकपात् शन्नो अज एकपात् शन्नो अज एकपात् देवो अस्तु शन्नो हिर्बुध्न्या देवो अस्तु शन्नो हिर्बुध्न्या देवो अस्तु शन्नो हिर्बुध्न्या अश्शं समुद्रः
अश्शं समुद्रः अश्शं समुद्रः शन्नो अपान्नपात् शन्नो अपान्नपात् शन्नो अपान्नपात् पेरुरस्तु शन्नः पृष्टिर्भवतु पेरुरस्तु शन्नः पृश्निर्भवतु पेरुरस्तु शन्नः पृश्निर्भवतु देवगोपा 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 इन्द्रो विश्वस्य राजति इन्द्रो विश्वस्य राजति इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे शन्नो अस्तु द्विपदे शन्नो अस्तु द्विपदे शं चतुष्पदे शं चतुष्पदे शं चतुष्पदे शन्नो वातः पवतागुं शन्नो वातः पवतागुं शन्नो वातः पवतागुं शन्नस्तपतु सूर्यः शन्नस्तपतु सूर्यः शन्नस्तपतु सूर्यः शन्नः कनिक्रदद्देवः शन्नः कनिक्रदद्देवः शन्नः कनिक्रदद्देवः पर्जन्यो अभिवर्षतु पर्जन्यो अभिवर्षतु पर्जन्यो अभिवर्षतु अहानिशं भवन्तु अहानिशं भवन्तु अहानिशं भवन्तु नश्यगुं रात्रिः प्रतिधीयताम् नश्यगुं रात्रिः प्रतिधीयताम् नश्यगुं रात्रिः प्रतिधीयताम् शन्न इन्द्राग्नी भवतामवोभिः शन्न इन्द्राग्नी भवतामवोभिः शन्न इन्द्राग्नी भवतामवोभिः शन्न इन्द्रावरुणा रातहव्या शन्न इन्द्रावरुणा रातहव्या शन्न इन्द्रावरुणा रातहव्या शन्न इन्द्रा पूषणा वाजसातौ शन्न इन्द्रा पूषणा वाजसातौ शन्न इन्द्रा पूषणा वाजसातौ शमिन्द्रा सोमासु विताय शय्योः शमिन्द्रा सोमासु विताय शय्योः शमिन्द्रा सोमासु विताय शय्योः शन्नो देवीरभिष्टय आपो भवन्तु पीतये शन्नो देवीरभिष्टय आपो भवन्तु पीतये शन्नो देवीरभिष्टय आपो भवन्तु पीतये शय्योरभिस्रवन्तु नः शय्योरभिस्रवन्तु नः शय्योरभिस्रवन्तु नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापश्शान्तिः पृथिवी शान्तिरापश्शान्तिः पृथिवी शान्तिरापश्शान्तिः ओषधयः शान्तिः ओषधयः शान्तिः ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे वनस्पतयः शान्तिर्विश्वे वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म देवाः शान्तिर्ब्रह्म देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि शान्तिः सामा शान्तिरेधि शान्तिः सामा शान्तिरेधि तच्चक्षुर्देवहितं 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 पुरस्ताच्छुक्रमुच्चरत्
पुरस्ताच्छुक्रमुच्चरत पुरस्ताच्छुक्रमुच्चरत पश्येम शरदशतं पश्येम शरदशतं पश्येम शरदशतं जीवेम शरदशतगुं जीवेम शरदशतगुं जीवेम शरदशतगुं शृणुयाम शरदशतं शृणुयाम शरदशतं शृणुयाम शरदशतं प्रब्रवाम शरदशतं प्रब्रवाम शरदशतं प्रब्रवाम शरदशतं शतमदीनास्याम शरदशतं शतमदीनास्याम शरदशतं शतमदीनास्याम शरदशतं भूयश्च शरदशतात् भूयश्च शरदशतात् भूयश्च शरदशतात् यज्जाग्रतो दूरमुदैति दैवं यज्जाग्रतो दूरमुदैति दैवं यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति तदु सुप्तस्य तथैवैति तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां दूरङ्गमं ज्योतिषां दूरङ्गमं ज्योतिषां ज्योतिरेकं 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 तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो येन कर्माण्यपसो मनीषिणो येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथेषु धीराः यज्ञे कृण्वन्ति विदथेषु धीराः यज्ञे कृण्वन्ति विदथेषु धीराः यज्ञे कृण्वन्ति विदथेषु धीराः यदपूर्वै यक्षमन्तः प्रजानां यदपूर्वै यक्षमन्तः प्रजानां यदपूर्वै यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो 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 धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्न ऋते किञ्चन कर्म क्रियते यस्मान्न ऋते किञ्चन कर्म क्रियते यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु ये नेदं भूतं भुवनं भविष्यत् ये नेदं भूतं भुवनं भविष्यत् ये नेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं परिगृहीतममृतेन सर्वं परिगृहीतममृतेन सर्वं परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता येन यज्ञस्तायते सप्तहोता येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु
तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामयजोगुं यस्मिन् ऋचः सामयजोगुं यस्मिन् ऋचः सामयजोगुं श्रियस्मिन् प्रतिष्ठिता श्रियस्मिन् प्रतिष्ठिता श्रियस्मिन् प्रतिष्ठिता श्रियस्मिन् प्रतिष्ठिता रथनाभाविवाराः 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 यस्मिग्गश्चित्तगुं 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 सर्वमोतं प्रजानां सर्वमोतं प्रजानां सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु। सुशारथिरश्वानिवयन् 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 मनुष्यान्ने नीयते मनुष्यान्ने नीयते मनुष्यान्ने नीयते भीषुभिर्वाजिन इव भीषुभिर्वाजिन इव भीषुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं हृत्प्रतिष्ठं यदजिरञ्जविष्ठं हृत्प्रतिष्ठं यदजिरञ्जविष्ठं हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु। स नः पवस्व शङ्गवे स नः पवस्व शङ्गवे स नः पवस्व शङ्गवे शञ्जनाय शमर्वते शञ्जनाय शमर्वते शञ्जनाय शमर्वते शञ्जनाय शमर्वते शम्राजन्नोषधीभ्यः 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 अभायन्नः करत्यन्तरिक्षम् अभायन्नः करत्यन्तरिक्षम् अभायन्नः करत्यन्तरिक्षम् अभायन्द्या वा पृथिवी उभे इमे अभायन्द्या वा पृथिवी उभे इमे अभायन्द्या वा पृथिवी उभे इमे अभायं पश्चादभायम् अभायं पश्चादभायम् अभायं पश्चादभायम् पुरस्तादुत्तराधाधरा पुरस्तादुत्तरादाधरा पुरस्तादुत्तरादाधरा दभायन्नो अस्तु दभायन्नो अस्तु दभायन्नो अस्तु अभायं मित्रादभायम् अभायं मित्रादभायम् अभायं मित्रादभायम् अमित्रादभायम् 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 ज्ञातादभायं परोक्षात् ज्ञातादभायं परोक्षात् ज्ञातादभायं परोक्षात् अभायन्नक्तमभायम् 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 दिवा नः सर्वा आशा दिवा नः सर्वा आशा दिवा नः सर्वा आशा मम मित्रं भवन्तु मम मित्रं भवन्तु मम मित्रं भवन्तु इति शान्तिकरणम्।